vyoma-samskrta-pathasalayaः लघुसिद्धान्त कौमुदी द्वितीयभागे त्रयोविंशे वाग्वर्धिनी वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। चिरकालादनन्तरं पुनः वर्गारम्भः अद्य भविष्यति। शास्त्राध्ययने इतः परं विघ्नाः न भवेयुः इति भगवन्तं सम्प्रार्थ्य आरम्भं कुर्मः। आदौ अष्टाध्याय्यां सप्तमाध्यायस्य द्वितीयः पादः अधीयमानः आसीत्। आदौ तत्र आरम्भतः सकृत् पठित्वा ततः अग्रे गच्छामः। ये वक्तुम् इच्छन्ति हस्तम् उन्नयन्तु। सुमिता भगिनी। Namaste Bhagini. Happy New Year to you. Can you hear me? Yes, I can hear you. Wish you the same. Arambam karomi. Atha saptamadhyayasya dvitiya pathah sichivriddhif parasmai padeshu atolrantasya vadavrajhalantasyachah neti myantakshana jagrinishveditam urnoter vibhasha atohalader lagho nedvashikriti तितुत्र तथा शिशु सरकसेषु च एका च उपदेशेनुदातात् श्रुकः किति सनिग्रह गुहोश्च कृसृभृवृस्तु दृश्रुश्रुवो लिटि श्वीदितो निष्ठायां यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु धृषि शशि वैयात्ये दृढस्थूलबलयोः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः घुषिरविशब्दने अर्धे सन्निविभ्यः अभेश्चाविदूर्ये नेरध्ययने वृत्तं वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषास्वनां कृशेर्लोमसु अपचितश्च हृह्वरेश्छन्दसि अपरिहृताश्च सोमे वरितः ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ता विशस्त्रशंस्त्रशास्त्रतरुत्रतरुत्रवरुत्रवरुत्र वरुत्रीरुज्ज्वलिति क्षमिति वमित्यमितीति च आर्धधातुकस्येड्वलादेः स्नुक्रमोरनात्मनेपदनिमित्ते ग्रहोलिटि दीर्घः भृतो वा न लिङि सिचि च परस्मैपदेषु इत्सनिवा लिङ्सिचोरात्मनेपदेषु ऋतश्च संयोगादेः स्वरति सूति सूयति धून्योदितो वा रथादिभ्यश्च निरः कुशः इन्निष्ठायां तीषसः लुभरुषरिषः सनीवन्तर्धभ्रश्च दम्भुश्रीस्वृयूर्नुभरज्ञपि सनां क्लिशक्त्वा निष्ठयोः पूङश्च असति क्षुधोरिट अंचेः पूजायां लुभो विमोहने चृव्रश्च्योक्वि उदितो वा सेसिचिकृतच्छृदत्रिदनृतः गमेरिट् परस्मै पदेषु न वृद्भ्यश्चतुर्भ्यः तासि च क्लृपः अचस्तास्वत्थल्यनिटो नित्यम्। बहु सम्यक् अभ्यस्तमस्ति। उत्तमम्। मासत्रये तदेव मया कृतम्। सम्यक्, बहु उत्तमम्। अन्ये केपि धन्यवादः। 41 सूत्रादारभ्य गीता भगिनी। इत्सनिवा लिङ्सिचोरात्मनेपदेषु ऋतश्च संयोगादेः स्वरित सूति सूयति
स्वरति सूति सूयति धूम्यूतितो वा रदादिभ्यश्चः निरकुशः इण्निष्ठायां तिषसः लुभरुषरिषः तीषसः दीर्घः तीषसः लुभरुषरिषः सनीवन्तर्धभ्रजदम्बुश्री स्वर्युर्नुभरज्ञपि सनां क्लिश त्वानिष्टयोः पुंगश्च वसति क्षुदोरिट अंचे पूजायां लुभो विमोचने विमोहनेति अत्र दोषः अस्ति हकारः भवेत् लुभो विमोहने जवृष्ट्योक्ति धृवृष्ट्योक्त्वि दृवृष्ट्योक्ति उदितो वा सेसिचि कृत श्रुत नृतः गमेरिट् परस्मैपदेषु नवृद्भ्यश्चतुर्भ्यः तासि च क्लिपः अचस्ताद्स्वत् तल्यनिटो नित्यम्। सम्यक् धन्यवादः राजलक्ष्मी भगिनी। नमस्ते भगिनी। इत्सनिवा लिंसि चोरात्मने पदेशो ऋतश्च संयोगादेः स्वरति सूति सूयति धूयोदितो वा रधादिभ्यश्च निरः कुशः इण्निष्ठायां तीषसः लुभरुषरिषः सनीवन्तर्धभ्रश्च दम्भुश्रीस्पृयूर्ण भरज्ञपि सनां क्लिशः त्वानिष्ठयोः पुंश्च वसति क्षुधोरिट अंचेः पूजायां लुभो विमोहने जृव्रश्च्योक्त्वि उदितो वा सेसिचिकृतच्छ्रुदच्छ्रुदनृतः गमेरिट् परस्मैपदेशो नवृद्भ्यश्चतुर्भ्यः तासि च कृपः अचस्तास्वत्थल्यनिटो नित्यम्। सम्यक् धन्यवादः। अग्रे लघुसिद्धान्तकौमुद्याः मूलभागः। पार्वती नटराज। नमस्ते भगिनी। मघवा बहुलम् उगिदचां सर्वनामस्थाने अधातोः अर्थः मघवा बहुलं भगवन् शब्दस्य इत्यन्तादेशः उगिदचां सर्वनामस्थाने अधातोरुगितः नलोपिनोञ्च तेश्च नुं स्यात् सर्वनामस्थाने परे मघवान् मघवन्तौ मघवन्तः हे मघवन् मघवद्भ्यां कृत्वा भावे मघवा सुटि राजवत्। श्वयुव मघोनाम् अतद्धिते अन्नन्तानां भानाम् येषामतद्धिते सम्प्रसारणं मघोनः मघवभ्याम्। सम्यक् धन्यवादः। धन्यवादः। मैथिली। नमस्ते भगिनी। नमस्ते भगिनी, श्रुणोति वा? श्रूयते श्रूयते। एवं श्वन् युवन् न सम्प्रसारणे सम्प्रसारणं सम्प्रसारणे परतः पूर्वस्य यनः सम्प्रसारणं न स्यात् इति यकारस्य नेत्वम् अत एव ज्ञापकात् अन्त्यस्य यनः पूर्वं सम्प्रसारणं यूनः यूना युवभ्याम् इत्यादि। अर्वा हे अर्वन् अर्वनस्तृ असौ अनङ्गः। एवं तत् पठितुम् अशक्ता अस्मि। अवर्णस्त्रासौ अहं चिन्ता नास्ति। नयः अर्वनस्तृ असौ अनङ्गः
नया रहितस्य अर्वन अर्वा अर्वन Arvan ityasya अर्वन् इत्यस्य अङ्गस्य तृ इन्त् इत्यन्तादेशो न तु सौ अर्वनन्तौ अर्वनन्तः arvantau arvantah. अर्वन्तौ अर्वन्तः अर्वद्भ्याम् इत्यादि. सम्यक्. धन्यवादः. बहोः कालात् पूर्वं यत् पठितं तस्य किञ्चिदिव पुनरवलोकनं कुर्मः. It's been a very long time. Hopefully you have all been in touch with the lessons, with the revision sessions. If not, please do make an effort to go back and at least look at the summaries of the chapters so that you can quickly come back to the groove. Shastra is not very forgiving. Dinadurdhvam ashabdikah kshanadurdhvam atarkikah iti uktihi asti. Ekam dinam व्याकरणशास्त्रं न पठ्यते चेत् तत्र शाब्दिकः नाम वैयाकरणः एव न. तार्किकानां तु इतोपि क्लेशः. क्षणादूर्ध्वम् अतार्किकः. एकं क्षणं यावत् शास्त्रविषये चिन्तनं न क्रियते चेत् शास्त्रं स्खलति इति. तत्र भिन्नैः कारणैः अस्माकं तु मध्ये छेदः अभूत्. तदर्थं क्षमां याचे. I am really sorry for such a long unscheduled break. I could not do classes in this period, but hopefully with time we will be able to catch up without much of a backlog. And I am also sorry for not responding to many emails. I think there are many emails and many messages on both WhatsApp and Telegram which are pending a reply. I am slowly trying to clear that backlog also, and if you have messaged me with any doubts or questions, I'll surely get to it in time. Tanmadhye vargepi yadi prashnaha santi nischayena prashtumarhanti. So we have been studying nakaranta shabdas, halanta pullingeshu nakarantaha shabdaha. So that was where we are. We started from hakarantas, right? Hayavarat, Land. Then makarantas we did. Then nakaranta. Nakarantas are probably one of the largest set of shabdas which are treated, especially in the Laghu Kaumudi, the largest variety among shabdas. So we have takara, we have jakarantas, and maybe dakarantas. So there are a few cases where there is quite a bit of variety. And nakaranta is one of them because the general structure is pretty simple, right? So always when studying Vyakarana, we have to go by the Utsarga Apavada. What is general, what is specific? So the general for nakaranta is Nalopah Pratipadikantasya. Standard for all nakarantas, if there is Padasamya, the nakara is deleted. In addition, in Sarvanamasthana, if there is an at the end, there is an upadha dirgha. If it is in, the upadha dirgha is only in supratyaya, in pullinga. So sarvanamasthane cha sambuddhau, followed by the inhan pusharyam nam shau, and saucha, there is a niyama. So there is a dirgha. So raja, rajanau, rajanaha, rajanam, rajanau. So dirgha in all sarvanamasthana except sambuddhi. Or if it is a innanta shabda, guni, guninau, guninaha, guninam, guninau. Right? So the dirgha only in supratyaya for innantas. Right? This is a standard one. The other common karya for annantas especially is the allopa by alloponaha, bhasamya. So sarvanamasthana, we have to always remember whether there is dirgha or not. When we come to bhasamya, for annantas, the general karya is alloponaha. So akara lopa, which does not happen if the an is preceded by a sanyoga. Na sanyogad vamantat. Vakaranta or makaranta sanyoga before an
prevents a lopa, like yajvan, atman, karman, brahman, lots of them. So these are some general rules to remember. After this, you have to go shabda by shabda, right? So what is specific for each shabda? Whenever we come across a shabda, we have to quickly be able to recollect if there is something special. Right? So if there is han at the end, so we saw vritrahan. Again, dirgha only in supratyaya. Then pushan aryaman, that is one set. Coming to the maghavan shabda, right? So maghavan is a very special shabda even among nakarantas, because it's actually gets completely transformed optionally. Maghava bahulam iti sutram asti. So this Maghava bahulam gives an optional adesha called tr to the shabda itself, right? So the nakara is replaced by takara. Tr is actually only takara with rakara as it samyaka varna. So t, nakara is replaced by ta, and it effectively behaves like a takaranta shabda, especially a takaranta shabda like say pathan, pathan, pathantau, pathantah, a shatranta shabda, right? Or matubanta shabda. We have standard in takarantas. We will see that later. We will get reach shatranta or matubanta. So this maghavat, once we apply maghava bahulam, it completely changes its nature to a takaranta shabda. And what happens specifically is there is a numagama, right? So numagama by ugidacham sarvanamasthane dhatoho. That is the whole purpose of adding this rikara as its samya, is to add a nakara in sarvanamasthana. Right? So there is a num as a agama, being mit, it is added after the last vowel. So antima achah paraha, antyadachah paraha, numagamaha. So numagama happens in all sarvanamasthana pratyayas. So we hear the nakara. Once you have the nakara, you have maghavan t and s. Supratyayasya halnyadina lopaha. We have maghavant. Then the takara is also deleted by sanyogantasya lopaha. We are left with maghavan. Now there is a very special thing which we say bahula grahana samarthyat upadhadirgha. In the sutra Maghava Bahulam, there is one very power-packed word inserted by Panini, which is called Bahulam. Right? So Bahulam is a word which has multiple implications. It is purely dependent on the lakshya, right? So based on the lakshya, it can take different forms, right? Kvachit pravrittihi, kvachit apravrittihi, kvachit vibhasha, kvachit anyadeva. So it can apply optionally, it cannot apply in particular cases, and so on. So in this particular case, what is the effect of bahula grahanam is to override the asiddhatva of takara lopa. Takara lopa done by sanyogantasya lopaha is technically asiddha, right? Because it is in the tripadi, but because of the bahula grahana samarthya, the asiddhatva is overridden. Once there is no asiddhatva, it becomes nakaranta, right? So nantasya upadhayaha dirghaha. So there is a dirgha. Maghavan. Maghavantau, maghavantaha, maghavantam, maghavantau ityatra tu numagamaha bhavati, and then anuswara parasavarna. So we have it. Starting from shas, right? So there is nothing special. Maghavataha, maghavata, maghavadbhyam, maghavadbhihi ityadi. So it is just jashtva and jashtva chartva ahead. So when there is no so
तत्र उगिरचाम् इति नुमागमः अनुस्वारपरसवर्णौ पदसंज्ञायां जष्ट्वचर्त्वे भवतः. When we come to the other part where the tru adesha is optional, Maghava bahulam ityanena tru adeshah vikalpena bhavati. When there is no tru adesha, we have a nakara at the end. Now this is mostly like Rajan Shabda. Right? So Raja Rajanau Rajanah Tatha Maghava Maghavanau Maghavanah. Supratyaye upadha dirghah bhavati nalopah pratipadikantasya iti nalopah bhavati. Anyatra sarvanamasthane upadha dirghah bhavati. Atra bhasamnyayam satyam. Yada bhasamnya bhavati tatra shva yuva maghona matadhite iti sutramasti. Tena kim bhavati? Tena samprasaranam bhavati. Samprasaranam nama igyana samprasaranam. So yan is replaced by ik. So the yan here is vakara. Vakara is replaced by ukara as samprasarana. Right? So it becomes magha u. And then we have the guna. So we get maghonaha, maghona, maghone ityadi. Yatra yatra ajadi pratyayaha tatra bhasamnya bhavati samprasaranam bhavati. So padasamnyayam tu nalopah pratipadikantasya ityanena nalopah bhavati iti vishesha. So when there is no tri adesha, it's like a normal nakaranta, annanta shabda with only the samprasarana as vishesha. When there is tri adesha, it is like a general takaranta shabda, like a shatranta or a matubanta shabda. Right? केचन प्रश्नाः सन्ति. So one was Maghavan ityatra tru adeshe krite shva yuva maghona matadhite ityasya prasaktihi kimartham na bhavati. इति चेत् तत्र अनः इति अनुवर्तते किल. लोपोनः इत्यनन्तरं तत्र अन्नन्तानाम् येषाम् इत्येव सूत्रार्थः दीयते. यत्र अन् इति अन्ते अस्ति तत्रैव सम्प्रसारणं विधीयते. अन्नन्तः मघवन् शब्दः श्वन् युवन्. तत्र अन्नन्त इति विशेषणस्य तात्पर्यं तु अत्रैव. यत्र अन्नन्तत्वम् अस्ति तत्रैव सम्प्रसारणं भवति. तृ आदेशे कृते तत्र अन्नन्तत्वं न भवति इत्यतः सम्प्रसारणं न भवति. द्वितीयः प्रश्नः अत्र अल्लोपोनः इति किमर्थं न प्रवर्तते इति प्रश्नः. अपवादः एतद् विशेषविहितत्वात् श्वयुव मघोना मतद्धिते इति विशिष्य भसंज्ञायामेव विधीयते. अल्लोपोनः इत्यपि भसंज्ञायाम् अङ्गस्य कार्यम्, इदमपि भसंज्ञायाम् इत्यतः. So this takes precedence because it is specifically for three shabdas, that is generic for all annantas. Shvayuva mahogona matadite is specific to only these three shabdas. Okay. Anyaha prashnaha. Okay, we'll come to Yuvan and then come back to the other two questions. So next we had the Shvan and Yuvan, both of which were part of the Shva Yuva Maghonam Atadhite Sutra. So there again there is nothing special. The normal structure is like Rajan Shabda. There is Upadha Dirgha and Nalopa. Then there is Upadha Dirgha Anyatra Sarvanamasthane. Shva yuva maghona matadhite ityanena atrapi vakarasya samprasaranam bhavati ukaraha. Right? So shvan becomes shun. Samprasaranam samprasarane krite samprasaranacha ityanena purva rupam api bhavati. Right? So we have shunaha, shuna, shune ityadi. Then shvabhyam, shvabhihi ityadishu nalopaha bhavati. So the only special thing here is the samprasarana. Even in Yuvan Shabda, that is the only thing which is special actually. So yu, u, naha, there is a savarna dirgha. The original ukara and the samprasarana ukara, ubhayoho savarna dirgha bhavati, ataha atra dirgha shruyate. There is a dirgha here.
In this context, we also discussed the sutra na samprasarane samprasaranam, because yuvan has two yan letters. There is yakara and there is vakara. The question was, which one should we take for samprasarana? Does samprasarana happen for both of these yan letters, or one? If one, which one? Right? So the sutra says samprasarane pare samprasaranam na bhavati. When there is samprasarana following, the samprasarana before it will not get a samprasarana. That is, when followed by a samprasarana, if there is another yan letter there, it will not get a samprasarana. So this serves to say both things. One, that the last yan of the anga should get samprasarana, because otherwise, if we start from the first one, you can go on making the na samprasarane samprasaranam becomes meaningless, right? Because you can never apply it. If you apply samprasarana to the first yan and then do for the second, then for the third, any samprasarana will never be followed by a samprasarana, and therefore the sutra would become pointless. Therefore, this shows that we always start from the last yan. And that is also actually a general case, whichever is closest to the nimitta. So usually we are doing samprasarana on the anga, which has that pratyaya as the nimitta. So the yan closest to the pratyaya should naturally get the samprasarana first. Now, can I also do for the other? Because see, usually what we do in many of the karyas, when we have that, pare, the nimitta is immediately after. So in such cases, we can always say there is vyavadhana by other letters. But in samprasarana, the letter for which we are doing samprasarana is usually not directly followed by the pratyaya, because it is somewhere like in yuvan and as. The vakara is also not directly followed by the pratyaya, and yakara is also not directly followed. There are some other letters in between, right? So in that case, we can argue that intervening letters do not matter. As long as there is a yan letter in the anga and you have the pratyaya, you can convert all of them to samprasarana. So in that case, this sutra comes up and prevents it, saying, if there has already been a samprasarana done, tasmin pare. Again, this is also not avyavahita saptami. It doesn't mean that you have, say, a samprasarana letter. The another yan letter should be immediately before it. Because generally, if you have two yan letters together, you will not have it because of Lopo, Vyorvali and other rules. It is very, very rare to have such cases. So there will always be one letter, right? So that is okay. When followed by a samprasarana letter, the earlier yan in the anga will not get a samprasarana because of na samprasarane samprasaranam. So there are some questions regarding this. So na samprasarane samprasaranam. So that was one question, that yakara is not immediately followed by the samprasarana. So as I said, in cases where it is impossible, we go for avyavahita. In cases where it is possible. In cases where it is not possible, even vyavadhana is acceptable. So in case of na samprasarane samprasaranam, whatever the context where the sutra can apply, there is always a vyavadhana between the two yan letters. So a yan letter will never be directly followed by a samprasarana letter, and therefore it is okay. It is not a badhaka in applying the sutra. Okay. Maghavan shvan ityadishu kimartham no sorry itopi alontyasya ityanaya eva antima yanaha eva bhavati kila. Alontyasya says an al adesha will apply to the last letter of the sthani, right? So
in Yuvan, the Vakara is not the last letter. It may be the last yan. Okay, but it is not the last letter. So there is no context for alontyasya in this particular case. In alloponaha, allopa, again, there also we don't need alontyasya. I am saying akarasyaiva lopaha. There the lopa is directly for akara. There is no question of a doubt. See, any paribhasha kicks in if there is a context for it to act. So if the allopa or lopa was given for the anga, then we should have applied alontyasya to say the last letter will get deleted. It is not giving lopa for the anga. It is directly saying akarasya lopaha. So we don't need alloponaha, I mean alontyasya in the context of alloponaha. So if shvayuva maghonam is atadhite, why is it placed before? Okay, and why to do apakarsha? See, the major consideration in placement is the prakarana. So shvayuva maghonam atadhite, there are several sutras which give samprasarana. So it technically, even though it is an apavada to alloponaha, Panini does not place them in the order of you have to have the utsarga and then only place apavada. That doesn't matter, right? If there is a question on where it belongs among other sutras which gives the same karya. That is, when we analyze Ashtadhyayi, that is what we see. Like say, for example, Dhralope Purvasya Dirghonaha. It is placed in the Sapara Saptadhyayi purely to put them together with the dirgha. So he says it's okay if we have to override asiddhatva twice, okay, because of it, but it belongs to that prakarana of dirgha. So shvayuva maghonam atadhite belongs to the prakarana of samprasarana. If he brings it after alloponaha, in the previous case he has said allopaha bhavati, here again he would have to say samprasaranam bhavati, which is gaurava. Again he has to change the karya. Rather than it, it's very obvious here that it is like allopa in the same context, and therefore it is an vishesha vidhana is obvious there, right? Even after we do samprasarana, we can apply alloponaha. Again, see, that is what, so allopo, the samprasarana for shvayuva maghonam atadhite is considered as an apavada. So in the same context of allopa, instead of allopa, we are doing the samprasarana. It may be true that because we are doing purva rupa, whether we do allopa or we do purva rupa, we end up with the same form. But there is no need to do that since it doesn't cause any harm. See, the general consideration we have is utsarga apavada. This is apavada. So instead of the normal allopa, we are applying the special karya called samprasarana. Samprasarana is normally followed by samprasaranacha. Right? So if we do that and we get the right form, there is no reason to take another route. Right? You may get the same thing with the other route. The form is not varying. So there is no hard and fast thing. But then when there is no problem, when we are arriving at the right form, there is no need to deviate from the normal route of samprasarana followed by the purva rupa. Can we do purva rupam first and then samprasaranam? Purva rupam between what? The purva rupa vidhana is samprasarana dachipare. Only if you have samprasarana, you can do the purva rupa. Otherwise, there is no possibility of doing the purva rupa. Okay. So I think we can go ahead. The last shabda we considered in those sessions was the Arvan shabda. Arvan is again a very old word, that is ancient word. It has lots of usages in the Vedas. It means a horse. Now Arvan, it also gets a tr adesha like Maghavan. So that is where it is. The tr is coming from Arvanaha tr. Okay, it gets a tr adesha.
Once it gets the tru adesha, it behaves like the maghavat after tru adesha, or as I said, like a normal shatranta shabda or matubanta shabda. So ugidacham sarvanamasthane dhatoho ityanena numagamaha bhavati. So arvantau, arvantaha, arvantam, arvantau. Then there is nothing. There is just the varna melana or jashtva-chartva. Arvanastrasavanayaha has two nishedhas. One, it does not apply in supratyaya. So in supratyaya, we have only arvan. So sarvanamasthane cha sambuddhau iti upadha dirghaha nalopaha pratipadikantasya. So we get arva like raja. Right? Arva and he arvan. Ubhayatrapi supratyaye pare tru adeshaha na bhavati. And a nayaha. Yadi nai tatpurusha samasaha kritaha asti. Na arvan anarvan, not a horse. Right? So anashva, anarvan, they are all popular examples used in the Shastra too, in various contexts. So anarvan again will not get a tru adesha. So what will happen? It will behave like a normal annanta shabda. So anarva, anarvanau, anarvanaha, like yajva, yajvanau, yajvanaha. There is also a vakaranta sanyoga. So there is no allopa. Anarvanam, anarvanau, anarvanaha. Anarvana, anarvabhyam, anarvabhihi ityadi bhavati. Right? So that was what we. There's a question. Can we do savarna dirgha first and then samprasaranacha? No. Whenever we have samprasarana, the first karya is samprasarana dachipare. Okay, then only you have the varna. Then whatever is the karya, we do the savarna dirgha. First samprasaranacha and then savarna dirgha. Rajyaha iti shabdesh chutvam kritva katham rutvam. See, Chutva is happening in a different place. Rutva is happening in a different place. Right? It doesn't affect each other. Asiddhatvasya kada prasaktihi bhavati. Yatra samanasthale karyamasti tayoho asiddhatvena kimopi siddhyati tada purvam prati param asiddham. Astu atra rutvam prati chutvam asiddham bhavennama kim bhavati tena. Neither of them is being affected. So I'm not saying it is correct. So as a good practice, we can do Rutva Visarga and then do the Shchutva. That's not a problem. So that is how a computer generated Prakriya will work. Right. So we do Sasajushoruhu, then do Kharvasanayor Visarjaniyaha, and then do Stoshchunashuhu. It is fine. Okay. But even in the other case, if I show Shchutva first, okay, let Shchutva be Asiddha. It does not really affect Rutva or Visarga. Right? So what I'm trying to say is not that you shouldn't write it the correct way. All I'm saying is when applying a Vyakarana Sutra, we have to be a bit aware of what you are doing and why, rather than blindly following a rule. So whenever we bring in Asiddhatva, is it significant or not is a question. Right. So if it is not significant, because Rutva Visarga is generally the last step, you see Jakara Nakara, you do Shchutva and then do Rutva Visarga. It's not a grave error. Of course, as I said, as a good practice, when in Tripadi, it is better to go in the order, just so that it is always, we are aware that we are operating within Tripadi. So you can definitely do Rutva, Visarga and then do the Shchutva. Nothing wrong in that too. Astu, Prathamaha Vagvardhini Prashnaha. Maghava Bahulam Atra Bahulagrahanasya Prayojanam. Evaktum Icchanti. Shyamala Ramachandra. Namaste Bhagini. Magava Bahulam Atra Bahulagrahanasya Prayojanam. Idam Sutram Tru Adeshaha Vidiyate. Padachedaha Magava
प्रथमैकवचनं षष्ट्यर्थे प्रथमा बहुलं प्रथमैकवचनं पूर्वतनसूत्रात् तृ इति अनुवर्तते अधिकारः अङ्गस्य इति अधिकारः असिद्धवत् अत्राभात् लघु कौमुद्यनुगुणं सूत्रार्थः मगवन् शब्दस्य वा तृ इति अन्तादेशः स्यात् ऋ इत्संज्ञा मगवन् इति प्रातिपदिकस्य अलोन्त्यस्य इति अन्त्यस्य नकारस्य स्थाने सकारः आदेशः क्रियते महा प्लस फनि निपातनद्वारा सकारान्तं प्रातिपदिकं लभ्यते सर्वासु विभक्तिषु रूपद्वयं भवति नकारान्तं प्रातिपदिकम् एकं रूपं राजन् शब्दवत् सकारान्तं प्रातिपदिकम् अपरं रूपं मगवत् तृ आदेशः पक्षे मगवत् इति भवति एकैकस्मिन् प्रत्यये रूपद्वयं साधयितुं शक्यते सूत्रे किमपि निमित्तं नास्ति अङ्गाधिकारे प्रत्ययं योजयित्वा ततः आदेशः क्रियते बहुलम् इति उक्तत्वात् तृत्वं विकल्पेन भवति वा विभाषा अन्यतरस्याम् एते शब्दाः विकल्पार्थं प्रयुज्यते पाणिनिना वा शरी विभाषा निश्योः जयोः अन्यतरस्याम् इत्यादि बहुलशब्दस्य उपयोगं पश्यामः अनया कारिकया बहुलशब्दस्य अर्थं वैशिष्ट्यं च जानीमः क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः क्वचित् विभाषा क्वचित् अन्यदेव शिष्टप्रयोगानुसृत्य लोके विज्ञेतम् एतद् बहुलग्रहणे तु एवं बहुलग्रहणस्य प्रयोजनं व्याकरणशास्त्रे ब्रह्मास्त्रमिव भवति बहुलग्रहणस्य बहवः अर्थाः सन्ति शिष्टप्रयोगानुसारेण उदाहरणं मगवन् शब्दस्य प्रथमैकवचनं रूपं पश्यामः मगवन् इति नकारान्तात् प्रातिपदिकात् प्रथमैकवचन विवक्षायां सुप्रत्यये परे मगवा बहुलम् इति सूत्रेण तृत्वपक्षे मगवत् इति स्थिते उगितजां सर्वनामस्थाने अधातोः इति नुमागमे हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सुलोपे संयोगान्तस्य लोपः इति तकारलोपे सर्वनामस्थाने च असम्बुद्धौ इति उपधादीर्घे च मगवान् इति रूपं सिद्ध्यति अत्र संयोगान्तस्य लोपः इति सूत्रं द्वारा त्रिपाद्याम् अस्ति परन्तु सर्वनामस्थाने च असम्बुद्धौ सपादसप्ताध्यायाम् अस्ति अत्र बहुलग्रहण सामर्थ्यात् एव नलोपस्य असिद्धत्वं बाधित्वा उपधादीर्घः कर्तुं शक्यते तदा मगवान् इति साधुरूपं सिद्ध्यति एवं शिष्टप्रयोगसाधनं बहुलग्रहणस्य प्रयोजनम् अस्ति धन्यवादः तलोपस्य असिद्धत्वं बाधित्वा मयापि वस्तुतः तत्र दृश्यांशे अनवाधानवशात् नलोपस्य असिद्धत्वं बाधित्वा इत्येव उक्तमिति मन्ये कैश्चित् तदापि उक्तं प्लीज करेक्ट इट तलोपस्य असिद्धत्वं बाधित्वा what are we deleting by संयोगान्तस्य लोपः it is the takara at the end मघवन् ट इत्यत्र अन्ते तकारस्य लोपः कृतः तस्य तलोपस्य असिद्धत्वं बाधित्वा तत्र बाधित्वा तत्र बहुलग्रहणम् आश्रित्य नकारान्तत्वम् इति मत्वा उपधादीर्घः क्रियते so please correct that I said talopa it was a slip of the tongue it is I mean I had said nalopa nalopasya asiddhatvam badhitva it is talopasya asiddhatvam badhitva because talopa is what we are doing and then using overriding the asiddhatva of the talopa we are considering it as a nakaranta and elongating the upadha सम्यक् तत्र आदौ सूत्रं मघवा बहुलम् इति सूत्रस्य अर्थः प्रतिपादितः तृ आदेशे कृते तत्र सुप्रत्यये मघवान् इति रूपं साधनीयं स एव शिष्टप्रयोगः अस्ति अतः तत्र कथम् इति चेत् बहुलग्रहणस्य प्रयोजनं तत्र तलोपस्य संयोगान्तस्य लोपः इति सूत्रस्य असिद्धत्वं बाधते बहुलग्रहणम् विकल्पः त्रि आदेशस्य विकल्पत्वमपि बहुलग्रहणस्य प्रयोजनमेव
So the speciality of Bahulam is that it is not just a normal Vikalpa, but a Vikalpa along with some other effects, okay, which depend on which Shabda or which Sutra we are applying. Astu, Dvitiyah Prashnaha Sutrarthaha Arvanastrasavanayah iti. Ye vaktumichanti? Maithili Bhagini. Arvanaha through, I'm sorry, Shamitam, Arvanaha tu asau anangaha. Tru ityeva. Arvanaha tru asau anayaha. Arvanaha tru asau anangaha. Etat niyamasutram tru adesha vidhanamatra vidiyate. Nang rahitasya. Vidhisutram kila. Niyamasutram nasti. Vidhisutram. किमर्थं चेत् असौ अत्र न विद्यते अन्यत्र भवति इति अस्ति किल नियम सत्यमेव किन्तु नियमसूत्रम् इत्युक्ते अन्येन सूत्रेण यत् प्राप्तं तस्य नियमनं यत्र क्रियते तदेव नियमसूत्रम् इत्युच्यते. अत्र असौ अत्र नास्ति इति कारणात् अहं चिन्तितवती. सत्यं किन्तु अनेनैव सूत्रेण विधानं क्रियते. सुभिन्ने स्थले नैभिन्ने स्थले एव विधानं. सः सूक्ष्माभिर यदि आदौ अर्वणः तृ इति विधानं कृत्वा सूत्रान्तरेण यदि तत्र क्वचित् न भवति इत्युच्यते तत्र नियमनम्. इदं तु विधिसूत्रमेव. यतोहि इदं नियमः इत्युक्ते अन्यः विधिः नास्ति अस्माकम्. एतत् विधिसूत्रं तृ आदेश विधानम् अत्र विधीयते. न रहितः अर्वन् शब्दस्य सुप्रत्ययं विहाय तृ आदेशम् अत्र क्रियते. अर्वणः षष्ठी विभक्ति प्रथमा षष्ठी विभक्ति एकवचनं तृ प्रथमा विभक्ति एकवचनम् असौ सप्तमी विभक्ति एकवचनम् अनङ्गः षष्ठी विभक्ति एकवचनम् अङ्गस्य अधिकारः. अतः सर्वत्र सुप्रत्ययं विहाय असौ इति कारणात् तृ आदेशम् अत्र न भवति. अत्र भवति अर्वन् औ तृ आदेशं कृत्वा उगिदचां सर्वनामस्थाने इति नुमागमे अर्वन्तौ इति भवति. नश्च पदान्तस्य जलि इति अनुस्वारे अर्वन्तौ अनुस्वारस्य इ परसवर्णः इति अर्वन्तौ. सर्वनामस्थाने नुमागमः भवति. अन्यत्र तृ आदेशः एव भवति. नुमागमः न भवति. अतः शस्प्रत्यय अनन्तरम् अर्वतः अर्वदा अर्वद्भ्याम् इति तृ आदेशः एव भवति. समाप्तं भगिनि. किमपि अन्यत् अस्ति वा? अनयः इत्यस्य अनयः इत्यस्य उदाहरणम् अनयः अर्वन् अर्वन् अनर्वन् अनर्वा अनर्वन् इति भवति किल. अनर्वन् अत्र उदितां सर्वनामस्थाने न भवति. परन्तु अन्य शब्दवत् अनर्वा अनर्वाणौ अनर्वाणः अनर्वाणम् अनर्वाणौ अनर्वणः वा. सत्यम्. अनर्वणः अनर्वणा अनर्वभ्याम् अनर्वभिः एवं भवति. उत्तमम्. धन्यवादः. सूत्रार्थे सूत्रं तत्र पदविभागः सूत्रार्थः कः उदाहरणं किं तदनुगुणं कथं रूपाणि सिद्ध्यन्ति. अन्ते असौ इति उक्तत्वात् सुप्रत्यये न भवति. अनयः इति उक्तत्वात् नै समासः क्रियते चेत् अनर्वन् इति शब्दस्य विषये इदं सूत्रं न प्रवर्तते इति अर्थः. सम्यक् प्रतिपादितम्. अत्र एकः प्रश्नः पुनः स्मरणार्थं. प्रक्रिया कथमस्ति? अर्वन् औ इति स्थिते अर्वणस्त्रसावनयः इत्यनेन तृ आदेशः क्रियते. अर्वत् औ. ततः उगिरचां सर्वनामस्थाने धातोः इत्यनेन नुमागमः क्रियते अन्त्यादचः परः. सो अर्वन् त् औ. इदानीं तत्र अस्माभिः उक्तं नश्चापदान्तस्य झलि इति अनुस्वारः. ततः
अनुस्वारस्य ययि परसवर्णः इति परसवर्णः क्रियते। अर्वम् इत्युक्ते अनुस्वारः भवति पुनः तत्र परसवर्णः नकारः। यदि न क्रियते, if we don't do anuswara parasavarna, what would be the problem? कः दोषः स्यात् यदि अत्र अनुस्वारः परसवर्णः न क्रियते? अनुस्वारे अहं न करोमि चेत् अर्वन् इत् औ अर्वन्तौ अर्वन्तौ एव सिद्ध्यति किल? अर्वन् तदेव इत् औ स एव प्रश्नः, तदेव सिद्ध्यति किल इति एव प्रश्नः। किमर्थं करणीयम् इति वा प्रश्नः? न क्रियते चेत् किं भवति? वस्तुतः करणीयमेव, न क्रियते चेत् किं भवति इति पश्यामः, अन्यानपि पृच्छामः। सायिनव्या? न जानामि भगिनि। चिन्ता नास्ति, णत्वं भवति। सम्यक् कुर्वन्ति इति स्पष्टम्। अर्वन्तौ इत्यत्र रेफः अस्ति किल? अ ऋ व अ न, तत्र रेफः अस्ति। अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन णत्वस्य प्राप्तिः अस्ति, यतोहि मध्ये विद्यमानः वकारः अकारः। Right? So if you remember the rule, we have a, r, v, a, n, and then you have the t, takara. Right? So atra nimittam asti rephah, atra nakarah asti, मध्ये विद्यमानं वर्णद्वयमपि अट् हयवरट् पर्यन्तमपि अस्ति, अतः अयमपि अट् अस्ति, अयमपि अट् अस्ति। तर्हि अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन णत्वस्य प्राप्तिः अस्ति। कथं णत्वं वार्यते? सायिनव्या? न श्रूयते। अधुना श्रूयते वा? श्रूयते। तत्र नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः क्रियते चेत् अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रस्य दृष्ट्या तु तत्र अनुस्वारः एव अस्ति, नकारः नास्ति, अतः णत्वं न भवति। सूत्रसङ्ख्यां स्मरति वा? संख्यां न स्मरणं। नश्चापदान्तस्य झलि इति तु तत्र अष्टमाध्यायस्य द्वितीयपादे वा तृतीयपादे अस्ति। णत्वसूत्रं अष्टमाध्यायस्य चतुर्थपादस्य प्रारम्भे अस्ति इति। सम्यक्, तावत् ज्ञायते चेदपि अलम्। अष्टमाध्याये तृतीयपादे चतुर्विंशं सूत्रं किं नश्चापदान्तस्य झलि इति। अट्कुप्वाङ्नुं व्यवायेपि इति तु अष्टमाध्यायस्य चतुर्थपादे द्वितीयं सूत्रमस्ति। अनुस्वारस्य ययि परसवर्णः इति परसवर्णः इतोपि अग्रे 58-59 किमपि अस्ति अनुस्वारस्य ययि परसवर्णः इति। 58 इति लिखामि, अहम् एक्चुअल संख्यां न स्मरामि। तत्र किमस्ति? अत्र अनुस्वारः क्रियते यदा णत्वसूत्रं प्रति आगच्छति, यथा इदानीं दृष्टं त्रिपाद्यां पूर्वं प्रति परं शास्त्रम् असिद्धम्। सो नट्वसूत्रं प्रति यत्र प्राप्नोति तदा तत्र नकारः एव नास्ति, स्थानी नकारः नास्ति इत्यतः णत्वं न भवति। अग्रे पुनः अनुस्वारस्य स्थाने नकारः भवति, किन्तु इदम् असिद्धमस्ति। णत्वसूत्रदृष्ट्या अग्रे कृतः पूर्वसवर्णः असिद्धः। णत्वसूत्रदृष्ट्या अत्र अनुस्वारः एव भवति, नकारस्य स्थानिनः अभावात् अत्र णत्वं न भवति। बहुषु स्थलेषु इदं भवति। अस्माभिः तत्र असिद्धत्वविषये कुर्वन्ति इति उदाहरणं दृष्टं। समानं वन्त् इत्यस्ति चेत् सर्वत्रापि ऋ व अ अग्रे किमस्ति इति चिन्तनीयं नास्ति। एतादृशेषु बहुषु णत्वनिवारणम् एवम् अनुस्वार परसवर्णयोः साहाय्येन क्रियते। नो चेत् अर्वण्टौ इति स्यात्। णत्वं क्रियते पुनः ष्टुत्वमपि क्रियते चेत्
णकार टकारौ श्रूयेताम्। अस्तु, अग्रे गच्छामः। न सम्प्रसारणे सम्प्रसारणम् इति अग्रिमः प्रश्नः। ये वक्तुम् इच्छन्ति हस्तमुन्नयन्तु। न केनापि सज्जता कृता वा? रूपसुधा भगिनी। नमस्ते भगिनी। वदामि वा? वदतु। सूत्रार्थः न सम्प्रसारणे सम्प्रसारणं, न सम्प्रसारणे सम्प्रसारणं, षष्ठोऽध्याये प्रथमपादे 37तम सूत्रं। पदच्छेदः न सम्प्रसारणे सम्प्रसारणम्, अनुवृत्तिः सम्प्रसारणम्। अत्र सूत्रे सम्प्रसारणम् इत्युक्ते इज्ञनसम्प्रसारणम् इति सूत्रेण यन्वर्णस्य स्थाने आदेशरूपेण विधीयमानः इक्वर्णः सम्प्रसारणं नाम्ना निर्दिश्यते। अर्थात् यवरल इ व र ल एतेषां स्थाने क्रमशः इ व र ल इति वर्णानां परिवर्तनं क्रियते। उदाहरणं व्यच् धातोः क प्रत्ययस्य योजनेन विचित इति अन्तिमरूपं सिद्ध्यति। एवं वच् धातोः त प्रत्यये परे वकारस्य सम्प्रसारणं कृते उक्त इति रूपं भवति। अत्र सम्प्रसारणम् इति अनादेशस्य विपरीत प्रक्रिया। एतादृशं सम्प्रसारणं भस्संज्ञायां ष्वन् युवन् मघवन् इत्येतेषां शब्दानां भस् सम्यकस्य अङ्गस्य तद्धितपिन्ने प्रत्यये परे षयुव मघो नाम तद्धिते इति सूत्रेण विधीयते। अत्र अतद्धिते इत्यस्मिन् अग्रे तद्धितप्रत्यय अस्ति चेत् अङ्गस्य सर्वनाम सम्प्रसारणं न भवति। उदाहरणं ष्वन् टा इत्यत्र इष् इव् अन् टा। अत्र वकारः यन् वर्णः, अतः षयुव मघो नाम तद्धिते इत्यनेन ष्वन् शब्दस्य वकारस्य उकारः सम्प्रसारणम्। अतः ष उ अन् आ ष उन् आ सम्प्रसारणाच्च इति उकार अकारयोः एकः पूर्वरूपम् उकारः शुना इति रूपं सिद्ध्यति। किन्तु युवन् शब्दस्य विषये तु भिन्नः। यथा तस्य सर्वनामस्थलेषु सामान्यतः क्रियाः अङ्गस्य उपधादीर्घः सुलोपः इति, किन्तु भस्संज्ञायाम् अस्य शब्दस्य प्रक्रियायां सम्प्रसारणे सम्प्रसारणम् इति सूत्रेण कर्तव्ये। अत्र यकारस्य वा वकारस्य वा अथवा उभयोऽपि वा इति प्रश्नः उदेति। अत्रैव न सम्प्रसारणे सम्प्रसारणम् इति प्रकृतसूत्रं यकारस्य सम्प्रसारणं निषिध्यते। एतस्मात् सूत्रात् सम्प्रसारणे परतः पूर्वस्य यणः सम्प्रसारणं न स्यादिति यकारस्य नेत्वम्। अतएव ज्ञापकान्तस्य पूर्वं सम्प्रसारणं षयुव मघोनां तद्धिते इत्यनेन विधीयमान सम्प्रसारणं प्रकृतसूत्रेण निषिध्यते। तथा च यदि शब्दे द्वे तदधिका वा यन्वर्णाः तर्हि अन्तिमयनः आदौ सम्प्रसारणम्, अन्येषां न इति ज्ञायते। तथा युवन् षस् प्रत्यये षयुव मघो नाम तद्धिते इति वकारस्य सम्प्रसारणं यु उ अन् अम् यु उन् अस् सम्प्रसारणाच्च इति पूर्वरूपम्। यूनस् अकसवर्णे दीर्घः इति सवर्णदीर्घः भवति। यूनः ऋत्वविसर्गौ च कृते यूनः इति रूपं सिद्ध्यति। एवं अन्यानि रूपाणि यूना यूने यूनः यूनि यूनोः यूनां चेति। हलादि प्रत्ययेषु परेषु पदसंज्ञायां नलोपः श्वभ्यां श्वभ्यः शस
युवभ्यां युवभ्यः युवसो चे इत्येति इति चेति मुख्यांशः स्वयुममघो नाम तद्धिते इति सूत्रे तद्धित भिन्न प्रत्यये परे प्रत्ययस्य स्थले एव संप्रसारणं भवति। तद्धिते प्रत्यये परे पश्यामः चेत् ष्वन् शब्दस्य अतिक्रान्त श्वानम् इत्यर्थे समासे कृते अतेषुणः इत्यनेन दच् इति तद्धितप्रत्ययस्य योजनेन अत्र संप्रसारणं न भवति, अतिश्व इति भवति। एवं यूनः भावः इत्यर्थे युवन् शब्दस्य अण् इति तद्धितप्रत्यये कृते तद्धितेश चामादेः इत्यनेन आदिवृद्धिं कृत्वा यौवन इति रूपं सिद्ध्यति। तथा च मघवा अण् इत्यस्मिन् शब्देपि मागन इति रूपं सिद्ध्यति। क्षयुव मघो नाम तद्धिते इति सूत्रे अल्लोपोनः इति अग्रिमसूत्रात् अनः इत्यस्य अपकर्षः अपि क्रियते। अनः येषामन्ते तादृशानां ष्वन् युवन् मघवन् एतेषां शब्दानामेव संप्रसारणं भवति इति तस्य अर्थः। धन्यवादः। तावदेव भगिनी। सम्यक् उक्तं, किन्तु अस्मिन् प्रसङ्गे तत्र श्वयुव मघो नाम तद्धिते इत्यस्य सम्पूर्णं विवरणं नापेक्ष्यते। अत्र तु न सम्प्रसारणे सम्प्रसारणम् इत्यत्र सूत्रार्थः सम्प्रसारणं नाम किं तत् यथा उक्तम् इज्ञनसम्प्रसारणम् इति। वर्णद्वयस्य सम्प्रसारणप्रसक्तिः कुत्र अस्ति? युवन् इत्यत्र अस्ति। तर्हि अनेन सूत्रेण कथम् एकस्यैव क्रियते पूर्वस्येणः सम्प्रसारणनिवारणं क्रियते एतावदुच्यते चेत् अस्मिन् प्रसङ्गे पर्याप्तं भवति। अस्तु, अग्रे क्रियाभ्यासः। एकः प्रश्नः अस्ति, मघवा बहुलम् इत्यत्र तृ आदेशः अनेकाल् अस्ति, तर्हि अनेकाल् शित्वस्य इत्यनेन सर्वादेशः भवेत् किल इति प्रश्नः। कथं अनेकाल्त्वम्? एकाल् अथवा अनेकाल् इति निर्णयः कथं क्रियते? इत्संज्ञकवर्णानां लोपे कृते एव। इदानीं कोऽपि आदेशः एकाल् अस्ति वा अनेकाल् अस्ति वा इति चेत् आदौ इत्संज्ञकवर्णस्य लोपं कृत्वा ततः कति वर्णाः सन्ति इति द्रष्टव्यम्। अत्र ऋ इत् इति तदर्थमेव उक्तं। ऋकारस्य इत्संज्ञायां तकारः एव आदेशः, सः एकाल् आदेशः। अत एव अलोन्त्यस्य इत्यनेन अन्त्यस्यैव भवति। अन्ये केऽपि प्रश्नाः सन्ति वा? अग्रे गच्छामः। This is just a collection of general शब्दास् for प्रक्रिया। ये वक्तुम् इच्छन्ति हस्तमुन्नयन्ति चेत् वक्तुं शक्यते। भ्याम् प्रत्यये परे। You can just try. This is purely, there is nothing wrong in trying. स्मरणं कुर्मः पूर्वतनसूत्राणाम् इति। तुरासाः भ्याम्। हेमा श्रीधर। न श्रूयते। इदानीं श्रूयते वा भगिनि? श्रूयते। क्षम्यताम्। अत्र तुरासाः योगः भ्याम् इति स्थितौ हकारान्तधातुः अस्ति, अतः होडः इत्यनेन निमित्तमस्ति झलि इति, अतः जलि परे होडः इत्यनेन तुरासाढ् भ्याम् इति भवति। इदानीं झलाब्जशोन्ते इत्यनेन मूर्धन्यढकारस्य
डकारः भवति इदानीं साड् इति रूपम् आगच्छति इति सहे साडः सः इत्यनेन तत्र षत्वं भूत्वा तुराषाढ्भ्याम् इति रूपम् आयास्यति सम्यक् तत्र तुराषाढ्भ्यां होढः इति ढत्वं जष्ट्वं ततः सहे साडसः इत्यनेन षत्वं तुराषाढ्भ्याम् इति द्वितीयं प्रयत्नं करोतु चिन्ता नास्ति आत्महन् योगः भ्याम् इति अस्ति अत्र नकारान्तम् अस्ति प्रायः वृत्रग्नः इति भवति वा इति भ्याम् इत्यस्ति भ्याम् इति अस्ति भ्याम् इति वर्तते चेत् तत्र पदसंज्ञा अस्ति इति कृत्वा तत्र नलोपः जायते तर्हि केवलम् आत्मः भ्याम् इत्येव भवति वा सम्यक् तावदेव नलोपः प्रातिपदिकान्तस्य अलोपः सम्यक् नकारान्तेषु प्रायः पदसंज्ञायाम् अन्यविशेषः न भवति सर्वनामस्थाने विशेषः भसंज्ञायां विशेषः परसंज्ञायां विशेषः इति बहु न्यूनः एव अग्रे सायिनव्य कासः बाधते बहु मन्द दुःभ्यां धातेर्धातोर्घः इति आकारस्य तत्र घादेशः भवति अतः परं तत्र एकाचो भशो भर्टृषन्तस्य स्थोः इति दकारस्य धकारादेशः ततः छलां जशोन्ते इति जष्ट्वं धुभ्याम् सम्यक् बहु उत्तमं शीघ्रं स्वस्था भूयात् दुःभ्यां तत्र दादेर्धातोर्घः डकारादिः धातुः अस्ति चेत् अन्ते विद्यमानस्य हकारस्य घत्वं भवति दुग्धभ्याम् इदानीम् एकाचो बशोभष् झषन्तस्य धोः इत्यनेन दकारस्य धकारः धुघ्भ्यां जलां जशोन्ते इति जष्ट्वे कृते धुग्भ्याम् इति रूपं भवति अग्रे उमादेवी भगिनी सुदिवो प्लस भ्याम् इति स्थिते दिव उत् इत्यनेन उकारः भवति सो सुद्युभ्याम् इति भवति दिव उत् उकारादेशः ततः यण् इको एणचि इति एणादेशे कृते सुद्युभ्याम् इति भवति इदम्भ्यां प्रयत्नं करोति वा इदं भ्याम् इति स्थिते हलिलोपः इत्यनेन इद् लोपः सारी इदं तदादि नामः इत्यनेन अकारः भवति आमेले दश्च भवति वा न अतो गुणे इति इदभ्याम् इति स्थिते तदादि नामः इत्यनेन अकार अतो गुणे इत्यनेन कार्यं पररूपं भवति तदा इदभ्याम् इदानीं हलिलोपः इत्यनेन इदः लोपे अभ्याम् अस्थिते सुपिच इत्यनेन दीर्घः आभ्यां भवति सम्यक् बहु उत्तमं हलिलोपः ततः सुपिच तत्र त्यदाद्यत्वं पररूपम् इति सामान्यं भवति ततः हलिलोपः इत्यनेन इद् इत्यस्य लोपः अतः अभ्यां सुपिच इति दीर्घे आभ्याम् इति भवति उत्तमम् अग्रे सुप् षष्ठी सप्तमी बहुवचन प्रत्ययः कोऽपि येन एतावता नोक्तं ते केऽपि प्रयतन्ते वा अर्णब महोदय महोदय श्रूयते वा श्रूयते
तर्हि लि युक्त सु प्रथमे तो होढः इति लिड् सु पुनः झलां जशोन्ते लिड् सु तर्हि अन्ते लिड् सु ध आगम दह सी धुट् ध आगम पुनः खरीच खरीच द्विवारं सरि लिट् सु एकं रूपं पुनः अन्यरूपमपि अस्ति अहं विस्मरामि अन्यरूपं तावदेव चर्त्वं लिड् सु इति स्थिते चर्त्वं क्रियते चेत् लिट् सु दुडागमः विकल्पे तर्हि केवलं लिट् अस्तु केवलं लिट्सु धुडागमः विकल्पेन धुडागमः भवति चेत् लिट्सु इति भवति नो चेत् लिट्सु सम्यक् अग्रे चतुर्सु चतुर्सु चतुर् तर्हि चतुर्सु तो अच्छा अच्छा चतुर्सु केवलं चतुर्सु एव न चतुर्षु आदेश प्रत्ययः आदेश प्रत्यययोः इत्यनेन चतुर्षु इत्यत्र षत्वं भवति तावदेव सम्यक् अग्रे नलिनी भगिनी गुणिन् सुप् इत्यत्र पदत्वं सिद्ध्यति इति कारणात् नलोपप्रातिपदिकान्तस्य इत्यनेन नलोपे कृते गुणि सु इति स्थिते तत्र इकारः अस्ति इति कारणात् आदेशप्रत्ययोः इत्यनेन गुणिषु इति भवेत् सम्यक् गुणिषु नलोपः ततः आदेशप्रत्ययोः इति षत्वं किं सु इत्यत्र किमः कः इत्यनेन कः इति आदेशः क सु इति स्थिते इदानीम् अदन्ताङ्गम् इत्यनेन बहुवचने झल्येत् इति के एत्वं भवति के सु इति स्थिते तदनन्तरम् आदेशप्रत्ययोः इत्यनेन केषु इति उत्तमम् अन्तिममपि प्रयतते वा प्रशां सु इत्यत्र तत्र नकारः भवति वा मम तत्र क्लेशः अस्ति एव पदान्ते भवति प्रशान् सु इति भवति तदनन्तरं नलोपप्रातिपदिकान्तस्य पुनः भवितुम् अर्हति वा पदसंज्ञा अस्ति इति कारणात् तदेव तत्र सिद्धं मोनोधातोः इति अग्रे अस्ति नलोपप्रातिपदिकान्तस्य इति आदौ एव अस्ति अष्टमाध्याये द्वितीयपादे षष्ट्येः ऊर्ध्वम् अस्ति मोनोधातुः तस्य सिद्धत्वात् नलोपः न भवति किं भवति प्रशान् सु तर्हि डसि धुट् डकारः नास्ति किल तत्र प्रशान्सु इत्येव भवति वा नश्च अग्रिमं सूत्रं नश्च इत्यनेन धकारः तदनन्तरं करिच इत्यनेन तकारः प्रशान्तसु इति अतः रूपद्वयं धुडागमे कृते मयापि डसि धुट् इति स्थापितं नश्च इत्यनेन धुडागमः ततः चर्त्वं भवति अतः प्रशान्तसु न भवति चेत् केवलं मोनोधातोः इति नकारादेशः प्रशान्तसु इति भवति सम्यक् सन्तोषः प्रायः सर्वेपि सर्वं स्मरन्ति अद्य नूतन दशांशानाम् आरोपणं कृतमस्ति 9:00 उपलभ्यते अतः अग्रिमसप्ताहादारभ्य यथा पूर्वं गुरुवासरे अभ्यासवर्गः भवति शुक्रवासरे वाग्वर्धिनी वर्गः भविष्यति येन अक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् धन्यवादः।